नमस्सर्वेभ्यः। अद्य विभक्तिवर्गे 12 पाठः। जून् मासस्य 18 दिनाङ्कः। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमूः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोः मतिरस्ति गुरौ मम पाहि गुरो। षष्ठी विभक्तिम् अधीयानाः स्मः। तत्र किञ्चित् पुनरावर्तनं कुर्मः। षष्ठी विभक्तिः द्वयोः पदार्थयोः सम्बन्धं द्योतयति। अतः सम्बन्धे षष्ठी इति सामान्यतया उच्यते। सः सम्बन्धः यः कोऽपि स्यात्। बहुविधाः सम्बन्धाः सन्ति। तत्र सर्वविधसम्बन्धं षष्ठी विभक्तिः द्योतयति। यथा रामस्य पिता, रामस्य पुत्रः, रामस्य राज्यं, रामस्य हस्तः इत्यादि। तत्र षष्ठी विभक्तेः रूपाणि अपि अस्माभिः ज्ञातानि। अकारान्तस्य पुल्लिङ्गस्य बालस्य बालयोः बालानाम् इति, नपुंसकलिङ्गे मित्रस्य मित्रयोः मित्राणाम् इति, आकारान्तस्त्रीलिङ्गे बालिकायाः बालिकयोः बालिकानाम्, ईकारान्तस्त्रीलिङ्गे गौर्याः गौर्योः गौरीणाम् इत्येवं रूपाणि भवन्ति। ततः गतवर्गे कृदन्तानां विषये अपि अधीतम्। धातुभ्यः द्विविधाः प्रत्ययाः योज्यन्ते, तिङ् प्रत्ययाः, कृत् प्रत्ययाश्च। येषां तिङ् प्रत्ययः अन्ते श्रूयते ते तिङन्ताः, येषां च कृत् प्रत्ययाः अन्ते श्रूयन्ते ते कृदन्ताः। शताधिकाः कृत् प्रत्ययाः सन्ति। केचन सामान्यप्रत्ययाः सर्वेभ्यः धातुभ्यः योज्यन्ते, केचन विशेषप्रत्ययाः केभ्यश्चित् धातुभ्यः एव योज्यन्ते। तत्र प्रत्येकं कृत् प्रत्ययस्य विशिष्टः अर्थः भवति। अर्थम् अनुसृत्य एव प्रयोगः कर्तुं शक्यते। केषाञ्चन कृदन्तानां निर्माणमपि अस्माभिः दृष्टम्। यथा भाव अथवा क्रियावाचकस्य ल्युट् प्रत्ययस्य तथा क्तिन् प्रत्ययस्य करणं, पठनं, गमनं, चलनम् इत्यादि ल्युट् प्रत्ययान्ताः। कृतिः, गतिः, मतिः, सृष्टिः इत्यादयः क्तिन् प्रत्ययान्ताः। एते सर्वेपि क्रियां बोधयन्ति, क्रियामेव बोधयन्ति, नान्यत् किञ्चित्। So they just indicate the plain kriya or action. अन्ये अपि प्रत्ययान्ताः दृष्टाः। पूर्वमेव क्त क्तवतु प्रत्ययान्ताः दृष्टाः। इदानीं पक्ता, श्रोता, गन्ता इत्यादि तृच् प्रत्ययान्ताः। पाचकः, कारकः, गायकः, नर्तकः इत्यादि कर्तृबोधकाः कृदन्ताः अपि दृष्टाः, ये कर्तारं बोधयन्ति। गन्ता इत्युक्ते गमनस्य कर्ता, द पर्सन हु गोस्। भोक्ता, द पर्सन हु ईट्स्। सो दे कर्तृर्थकाः प्रत्ययाः। ततः कृदन्तस्य योगे षष्ठी विभक्तिः भवति। सो कस्य भवति? कर्तरि षष्ठी भवति अथवा कर्मणि षष्ठी भवति। रामायणं वाल्मीकेः कृतिः। वाल्मीकेः कृतिः अर्थात् वाल्मीकिः कृतवान् इत्यर्थः। अतः वाल्मीकिः कर्ता। वाल्मीकिः रामायणस्य कर्ता।
वाल्मीकिः रामायणं कृतवान् रामायणस्य कर्ता अतः अत्र रामायणम् इति कर्म एवं कृदन्तयोगे कर्तरि अपि षष्ठी कदाचित् भवति कदाचित् कर्मणि भवति एतत्तु अधिकप्रयोगेनैव ज्ञातुं शक्यते पाल् प्रश्नः अस्ति वा Oh, yeah. When you you have written Kridanta Yoge, I thought I heard you say Kridantasya Yoge. Kridantasya yoga is a split or a samasa being split. Kridantasya yogaha, Kridanta yogaha. It's a samasta pada. So both of them mean the same. Right. Okay. Yeah. Okay. So idanim adya shashti vibhaktehe इतोपि कांश्चन अभ्यासान् कुर्मः सर्वनामपदानां षष्ठी विभक्तिः एतावता न दृष्टा तस्य तयोः तेषाम् इति पुल्लिङ्गे नपुंसकलिङ्गे च रूपं भवति सः इत्यस्यापि तस्य तयोः तेषां तत् इत्यस्यापि तस्य तयोः तेषां स्त्रीलिङ्गे तस्याः तयोः तासाम् एवमेव पुं नपुंसकयोः एतस्य एतयोः एतेषाम् स्त्रीलिङ्गे एतस्याः एतयोः एतासाम् अहम् इत्यस्य मम आवयोः अस्माकम् अत्र रूपद्वयम् अस्ति मम मे आवयोः नौ अस्माकं नः इति रूपद्वयं भवति इदानीम् एकं रूपं जानीमः मम आवयोः अस्माकम् एवं तव युवयोः युष्माकम् इति युष्मच्छब्दस्य रूपाणि तस्य तयोः तेषां तस्याः तयोः तासाम् एतस्य एतयोः एतेषाम् एतस्याः एतयोः एतासां मम आवयोः अस्माकं तव युवयोः युष्माकम् इत्येवं रूपाणि भवन्ति इदानीम् एतेषां रूपाणाम् अभ्यासं कुर्मः एकवचनवाक्यानि रचनीयानि अत्र कानिचन सर्वनामानि सन्ति तेषां षष्ठी विभक्तिः उपयोक्तव्या ये वक्तुमिच्छन्ति कृपया हस्तानुन्नयन्तु हरमन्दर सिंह महोदय तस्य पुस्तकं एतस्याः पुस्तकं मम पुस्तकं तस्य पुस्तकं तस्याः पुस्तकं तव पुस्तकं एतस्य पुस्तकं एतस्य पुस्तकं सम्यक् इदानीम् अत्र कानिचन वाक्यानि सन्ति तत्र रिक्तं स्थलं पूरणीयं वाक्यं दृष्ट्वा तदनुगुणं पूरणीयम् राव Can you hear me? श्रूयते दृश्यते वा सः बालकः नाम रमेशः तस्य बालकः नाम रमेशः तस्य बालकस्य इति भवेत् तस्य बालकस्य रमेशः राइट तस्य नाम रमेशः तस्य बालकस्य नाम अथवा तस्य बालकस्य नाम रमेशः ओके बालिकायाः सर्वनाम्नः षष्ठी विभक्तिः
सा तासा बालिकायाः पुस्तकं पुनः तासां तस्याः बालिका एकवचनं सा बालिका एतत् तस्याः पुस्तकम् सा बालिका एतत् तस्याः पुस्तकम् वेङ्कटेश्वरन् एतत् मम मित्रम् एतस्य गृहं समीपे एव अस्ति सम्यक् एतत् मम मित्रम् एतस्य गृहं समीपे एव अस्ति अहं छात्रः मम नाम रमेशः सम्यक् अहं छात्रः मम नाम गणेशः बालचन्द्रन् त्वं कदा आगता तव अनुजः कुत्र सम्यक् त्वं कदा आगता तव अनुजः कुत्र तस्याः बालिकायाः नाम गिरिजा सम्यक् तस्याः बालिकायाः नाम गिरिजा उत्तमम् एतेषु वाक्येषु कस्यचित् अर्थः न ज्ञायते चेत् कृपया पृच्छतु please ask. I mean, these are all common sentences, but if you do not understand any sentence fully, please ask. Geeta Ramachandran इदानीं द्विवचनवाक्यानि वक्तव्यानि सर्वनाम्नां द्विवचनरूपाणि उपयुज्य वाक्यानि सः तयोः तयोः नृत्यं तयोः नृत्यं एतस्याः नृत्यं द्विवचनम् एतयोः नृत्यं आवयोः नृत्यं तस्य तयोः नृत्यं सा is तयोः नृत्यं सम्यक् वदतु अग्रे समापयतु the others continue please shall I continue? yes oh okay त्वं is युवयोः नृत्यं एतयोः नृत्यं एतयोः नृत्यं सम्यक् धन्यवादः इदानीम् एवमेव रिक्तस्थलं सर्वनामपदस्य षष्ठीविभक्त्या पूरणीयम् मलकोण्डय्य हरि ओम् एतौ गजौ तस्य तयोः देहः एतौ अस्ति तस्य तयोः एतस्योः देहः एतयोः देहः पर्वताकारः अस्ति एतौ गजौ एतयोः देहः पर्वताकारः अस्ति आवां बालौ आवयोः शाला दूरे अस्ति सम्यक् आवां बालौ आवयोः शाला दूरे अस्ति पॉल हे मम अनुजे
अहं तयोः अग्रजः सम्यक् ते मम अनुजे अहं तयोः अग्रजः तौ आम्रवृक्षौ तौ आम्रवृक्षौ तयोः फलानि बहु मधुराणि तौ आम्रवृक्षौ तयोः फलानि बहु मधुराणि थैंक यू Okay, thank you. रामानुजन युवां कौ युवयोः माता कुत्र अस्ति युवयोः माता कुत्र अस्ति एते मलिनकूप्यौ एतयोः जलं पानयोग्यं नास्ति सम्यक् एते मलिनकूप्यौ एतयोः जलं पानयोग्यं नास्ति इदानीं बहुवचनवाक्यानि रचनीयानि सर्वनामपदानां बहुवचनरूपाणि उपयुज्य उमाशंकरी I think you have muted yourself. You have to unmute. तेषां शाला Sorry. श्रूयते? तेषां श्रूयते वदतु तेषां शाला एतेषां शाला अस्माकं शाला तेषां शाला तासां शाला युष्माकं शाला एतस्याः शाला एतस्य बहुवचनं एतयोः एतेषां शाला एतेषां शाला सम्यक् शारदा गोपाल एतानि गृहाणि एतेषां निर्माणं मया कृतम् एतानि गृहाणि एतेषां निर्माणं मया कृतम् एताः शाटिकाः सुन्दर्यः एतासां मूल्यं किम् सम्यक् एतासां मूल्यं किम् शिवराम कुलकर्णी नमो नमः वयं छात्राः अस्माकं कर्तव्यम् अध्ययनं वयं छात्राः अस्माकं अध्ययनं ते अध्यापकाः वयं तेषां शिष्याः ते अध्यापकाः वयं तेषां शिष्याः श्रीधर श्रीनिवासन नमस्ते यूयम् आगच्छत युष्माकम् आगमनेन ते सन्तुष्टाः भवन्ति युष्माकम् आगमनेन ते सन्तुष्टाः भवन्ति ताः पत्रिकाः पत्रिकाणां पठनं नो सर ताः तेषां पठनं पत्रिकाः स्त्रीलिङ्गे तासां पठनं समाप्तं सम्यक् तासां पठनं समाप्तम् अत्र कश्चन प्रश्नः अस्ति लास्ट् मीनिङ्ग् पूर्वतन अभ्यासे अन्तिमवाक्यस्य अर्थः एताः मलिनकूप्यः
Malinaha kupyah, bottles dirty or unclean. Etasam jalam panayogyam nasti. So the water is not, their water is not fit to drink. Panasya yogyam panayogyam. Atra sarvesham vakyanam artha avagamyate in this exercise. I think they are all fairly. इदानीम् अग्रे गच्छामः षष्ठी विभक्तौ अन्तिमः अंशः कृत्यप्रत्ययाः इति सन्ति अस्माभिः गतवर्गे कृदन्ताः अधीताः धातुभ्यः प्रत्ययाः योज्यन्ते तेषां कृत् इति नाम भवति तेषु कृत् प्रत्ययेषु मया उक्तं कृत् प्रत्ययाः प्रायः सार्धैकशतं नियर्ली 150 सन्ति तेषु सप्त प्रत्ययाः कृत्य प्रत्ययाः इति उच्यन्ते so kritya pratyayas is a subclass of krit pratyayas so about 7 pratyayas among all those krit pratyayas they are designated as kritya so there is no meaning for kritya here it is just a name like vriddhi or guna samnya krityaha iti samnya so sapta pratyayah santi yesham kritya pratyayah iti uchyante अस्माभिः रूपत्रयं दृश्यते चेदलम् इदानीं करोति इत्यस्ति तस्मात् कर्तव्यं करणीयं कार्यम् इति रूपत्रयं सिद्ध्यति कर्तव्यम् इति तव्यत् प्रत्ययः करणीयम् इति अनियर् कार्यम् इत्यत्र ण्यत् इति प्रत्ययः एते सर्वेपि कृत्य प्रत्ययाः the tavyat aniyar and the yat or nyat so they are called as kritya pratyayas okay evameva gacchati ityasti chet gantavyam gamaniyam gamyam pathati ityatra pathitavyam pathaniyam pathyam likhati lekhitavyam lekhaniyam lekhyam so etani sarvani rupani kritya pratyayantaani iti uchyante mainly the tavya aniyar and the yat or nyat so these are forms that we are all familiar with okay. so ete pratyayah kasmin arthe bhavanti the common meaning we know is the vidyartha kartavyam must be done gantavyam must be gone Patitavyam must be read. So that is the meaning in which we commonly use these words, right? So something that has to be done or that must compulsorily be done. So there are also other senses in which they are used. They can be used in the sense of that something that can be done, okay? Arharthe, or just something that is done, karmarthe. So there are different senses in which these words are used. The most common sense is the vidyartha. The must be done ityarthe bhavati so etesham prayogah yada bhavati tada vibhakti dvayam upayoktum shakyate eka shashti vibhaktihi apara tritiya vibhaktihi kartari the kartripada we know that with kridantas the kartripada gets shashti so if it is a kritya pratyayanta then the kartripada can be either in shashti or in tritiya tha lokahitam mama karaniyam or maya karaniyam so the song uses shashti lokahitam mama karaniyam but lokahitam maya karaniyam is also correct in both cases aham is the karta must be done by me I am the one who has to do lokahita what is good for the world atah tatra shashti api bhavati tritiya api bhavati lokahitam mama karaniyam maya karaniyam evam eshah pathah chhatranam pathitavyah chhatraihi pathitavyah must be read by the students meaning is the same meaning will not change you are just changing the vibhakti the meaning is the same this lesson must be read by the students rakshasaah ramena vadhyaah ramasya vadhyaah the demons must be killed vadhya
Vadha is from Hana Dhatu, which is to kill. So must be killed by Rama. Rakshasaha Ramena Vadhyaha Ramasya Vadhyaha. So Karaniyam Patitavyaha Vadhya. So when we are using these three pratyayas, then we can use either Tritiya or Shashti. Ubhayoho vibhaktyoho prayogaha bhavitum arhati. Idanim atra Shashti vibhaktim upayujya ekavachana vakyani vaktavyani. Ye vaktum icchanti kripaya hastam unnayantu. Sharada Shankara Narayana. न श्रूयते. Please check if your mic is connected well. श्रूयते. वदतु. Okay. Somebody else? Malakondaya Mahoday. हरि ओम्. बालः कार्यं खलु. कार्यं करणीयं. न न तत्र तृतीया अथवा षष्ठी उपयोक्तव्यम्. बालस्य कर्तव्यं. बालस्य कार्यं तृतीया बालेन कार्यं. सम्यक्. बालस्य कार्यं बालेन कार्यं. देव्याः कार्यं देव्या कार्यं. देव्या कार्यं. देव्याः कार्यं देव्या कार्यं. मम कार्यं मया कार्यं. मित्रस्य कार्यं मित्रेण कार्यं. अम्बायाः कार्यं अम्बया कार्यं. Yeah, thank you. Next. Uma Shankari. Amba. श्रूयते. अम्बायाः कार्यं अम्बाया कार्यं. अम्बायाः इति कार्यम् अथवा अम्बया कार्यम्. अम्बया कार्यं. तव कार्यं त्वया कार्यं. सम्यक्. तव कार्यं त्वया कार्यं. एतस्य कार्यं एतया कार्यं. एतेन कार्यम्. एतस्य कार्यम् एतेन कार्यम्. तस्याः कार्यं तया कार्यं. तस्याः कार्यं तया कार्यम्. इदानीं द्विवचनवाक्यानि रचयामः. द्विवचनपदानां षष्ठी तथा तृतीया प्रयोक्तव्या. हरमन्दर सिंह महोदय. मित्रे पठनीयं. मित्रयोः पठनीयं. मित्राभ्यां पठनीयं. सम्यक्. मित्रेभ्यां. न मित्राभ्यां. सम्यक्. मित्रयोः पठनीयं मित्राभ्यां पठनीयं. तयोः पठनीयं. ताभ्यां
ताभ्यां पठनीयम् आवयोः पठनीयम् अस्मभ्यं पठनीयम् मया आवाभ्यां पठनीयम् आवयोः पठनीयम् आवाभ्यां पठनीयम् नार्याः पठनीयं द्विवचनं नार्योः पठनीयं नारीभ्यां पठनीयम् सम्यक् धन्यवादः Paul Yes, it's ete patrinam. So ete balike etayoho. Oh yeah, okay. Balike balikayoho pataniyam. Balikabhyam pataniyam. Etayoho pataniyam. एताभ्यां पठनीयम् छात्रयोः पठनीयम् छात्राभ्यां पठनीयम् युवयोः पठनीयम् अस्माभ्यां पठनीयम् युवाभ्यां पठनीयम् युवयोः पठनीयं युवाभ्यां पठनीयम् Thank you. Yeah, thank you. Next. इदानीं बहुवचनवाक्यानि बहुवचने षष्ठी तथा तृतीया विभक्त्योः प्रयोगः कर्तव्यः राव महोदय Yes. अस्माकं गन्तव्यं अस्माभ्यं पठनीयम् अस्माभिः गन्तव्यम् अस्माभिः पठनीयम् ओके सख्यानां पठनीयं गन्तव्यं सखीनां गन्तव्यं सख्यः इति स्त्रीलिङ्गे बहुवचनं सखी सख्यौ सख्यः सखीनां गन्तव्यं सख्यैः गन्तव्यं सखीभिः गन्तव्यं सखीभिः गन्तव्यं I'm doing everything wrong today. No problem, it's fine. No. Next. तेषां गन्तव्यं तस्यै तेन तयोः तेन ताभ्यां तेषां तेन ताभ्यां तैः पुल्लिङ्गे so te is pullinga तैः तेषां गन्तव्यं तैः गन्तव्यं पुरुषाः पुरुषाणां गन्तव्यं पुरुषैः गन्तव्यं सम्यक् पुरुषाणां गन्तव्यं पुरुषैः गन्तव्यं शारदा नमस्ते हा वदतु युष्माकं गन्तव्यं युष्माभिः गन्तव्यं
सम्यक् मित्राणां गन्तव्यं मित्रैः गन्तव्यं मित्रैः गन्तव्यं एतासां गन्तव्यं एताभिः गन्तव्यं महिलानां गन्तव्यं महिलाभिः गन्तव्यं सम्यक् एवं कृत्यप्रत्ययानां योगे षष्ठी विभक्तिः अपि भवति तृतीया विभक्तिः अपि भवति इदानीं कानिचन वाक्यानि सन्ति तिङन्ते सन्ति वयं पठामः यथा अहं करोमि इत्यस्ति तदा तस्य परिवर्तनं कर्तव्यं यथा अहं करोमि इत्यस्ति चेत् मया करणीयं मम करणीयं you can use any of the kritya pratyayantas whichever any one is fine so you can say maya kartavyam mama kartavyam or maya karaniyam mama karaniyam similarly yadi aham tvam likhasi just it tvaya lekhitavyam tava lekhitavyam evam parivartanam karaniyam tigantavakyasya krudantavakyam श्रीधर नमस्ते वयं पठामः अस्माकं पठितव्यं अस्माभिः पठितव्यं सम्यक् अस्माकं पठितव्यम् अस्माभिः पठितव्यं ते गच्छन्ति तेषां गन्तव्यं तैः गन्तव्यं सम्यक् तेषां गन्तव्यं तैः गन्तव्यं so next वेंकटेश्वरन् सः क्रीणाति सः क्रीणाति तस्य कर्तव्यं क्रीणाति क्रेतव्यं क्रेतव्यं yeah क्रेतव्यं तस्य क्रेतव्यं तेन क्रेतव्यं तस्य क्रेतव्यं तेन क्रेतव्यं एषा नृत्यति एषा नृत्यति एतेषां एतस्याः नर्तितव्यं एताभिः नर्तितव्यम् एकवचनम् एतया नर्तितव्यम् एतस्याः नर्तितव्यम् और एतया नर्तितव्यम् शारदा गोपाल युवां खादतः युवयोः खादनीयं खादनमपि अस्ति किल खादनमस्ति but with खादनं you will not tritiya you will get because it's not kritya युवाभ्यां खादनीयं सम्यक् युवयोः खादनीयं युवाभ्यां खादनीयम् ताः शृण्वन्ति तासां श्रोतव्यं सम्यक् ताभिः श्रोतव्यं
तासां श्रोतव्यं ताभिः श्रोतव्यम्. Anybody else? Those who have not tried would like to try? Balachandran. बालः लिखति बालेन लेखनीयं बालस्य लेखनीयं. सम्यक्. बालेन लेखनीयं बालस्य लेखनीयम्. बालिकाः हसन्ति बालिकया बहुवचनं बालिकाभिः हसन्ति हसितव्यं बालिकाभिः हसितव्यं बालिकानां हसितव्यं. सम्यक्. बालिकाभिः हसितव्यं बालिकानां हसितव्यम्. Anybody else would like to try? This is the last exercise for the day, so you can try it out. Padmanabhan. I'll try it. नमस्ते. अश्वाः धावन्ति. अश्वानां धावितव्यं. अश्वैः धावितव्यं. शुनकयोः रक्षितव्यं. शुनकाभ्यां रक्षितव्यं. सम्यक्. शुनकयोः रक्षितव्यं शुनकाभ्यां रक्षितव्यम्. Yes, Paul. Okay, Girija Namati. Girijaya Namantavyah. Nantavyam. Nantavyam. Okay, and Girijayah Nantavyam. गिरिजया नन्तव्यं गिरिजायाः नन्तव्यम्. Mitrani vadanti. So it's mitrasya, no, okay, not that, mitra, okay, mitraihi. Excuse me, just one moment. I'm sorry. Mitraihi vadaniyam. Mitranam vadaniyam. Looks like somebody just woke up. Okay. Yeah. Somebody just woke up. Sorry. Okay. Yeah, I know. So, Mitranam vadaniyam. Mitranam vadaniyam. And mitraihi vadaniyam. Samyak. Mitranam vadaniyam mitraihi vadaniyam. Okay. Thank you.
So prashnah asti vaktavyam. Vaktavyam is not from this dhatu. This dhatu would be vaditavyam, but we use vaktavyam in the same meaning. So mitranam vaktavyam, mitraihi vaktavyam ityapi sadhu eva. Okay. So next, Shivaram Kulkarni. Devaha dadati. Devaihi दातव्यम देवानां दातव्यम देवानां दानीयम देवानां दातव्यम देवानां दानीयम देवैः दातव्यम देवैः दानीयम. Correct. The other form is deyam. Devaihi deyam, devanam deyam. Yes. नार्यः पचन्ति नारीभिः पचनीयं नारीणां पचनीयं नारीभिः पचितव्यं पक्तव्यं नारीणां पक्तव्यं. Samyak. Anybody else would like to try? Others? Those who have not tried, please volunteer. There are only 4 more sentences, I guess. So, 2 people. Sharma. तया स्वीकर्तव्यं तस्याः स्वीकर्तव्यं मया स्मर्तव्यं मम स्मर्तव्यं मया स्मर्तव्यं मम स्मर्तव्यं. सम्यक्. The last. Rao. Yeah. त्वम् आगच्छसि त्वया आगन्तव्यं तेन तेन आगन्तव्यं. षष्ठी of त्वं. तव तव आगन्तव्यं. त्वया आगन्तव्यं तव आगन्तव्यं. तौ तिष्ठतः. तौ द्विवचन. So तवाभ्यां तिष्ठितव्यं. ताभ्यां स्थातव्यं. स्थातव्यं. What is it? स्थातव्यं. ताभ्यां स्थातव्यं. तयोः स्थातव्यं. सम्यक्. ताभ्यां स्थातव्यं तयोः स्थातव्यं. सो अत्र यस्यापि मया 3 रूपाणि दर्शितानि. यस्य कस्यापि प्रयोगः कर्तुं शक्यते. अहं वदामि, the forms in different pratyayas fall beyond the scope of this particular course because we are dealing with vibhaktis. But just in case you would like to know, I will just recite the forms in the 3 different things, so you can refer to it if you would like. So pathati would be pathaniyam, pathitavyam, pathyam. So gachanti, gantavyam, gamaniyam, gamyam. Krinati, kretavyam, krayaniyam, kreyam. Nrityati, nartitavyam,
Nartaniyam, nrityam. Khadati, khaditavyam, khadaniyam, khadyam. Shrunvanti, shrotavyam, shravaniyam, shravyam. Likhati, lekhaniyam, lekhitavyam, lekhyam. Hasanti, hasaniyam, hasitavyam, hasyam. Dhavanti, dhavaniyam, dhavitavyam, dhavyam. Rakshati, rakshaniyam, rakshitavyam, rakshyam. Namati, nantavyam, namaniyam, namyam. Vadanti, vaditavyam, vadaniyam, vadyam. Dadati, datavyam, daniyam, deyam. Pachanti, paktavyam, pachaniyam, pachyam. Svikaroti, svikartavyam, svikaraniyam, svikaryam. Smarami, smartavyam, smaraniyam, smaryam. Agachati, agantavyam, agamaniyam, agamyam. Tishtati, sthatavyam, sthaniyam, stheyam. Okay. So these forms you will know either when we do the section on Kridantas or the Ardhadhatukas. Yes, you can know through those. Soumyaji, what was the last one? You had Stheyam, sthatavyam, sthaniyam, stheyam. That teyam? Stheyam. Teyam. Stheyam. Teyam. Yeah. Yeah, okay. So akarantas usually deyam, stheyam, peyam. So they get the etva. Okay. Okay. No, I just didn't hear the sakara for some reason. That was yeah. So, thank you. Okay. So anyah ekah prashnah asti. Are krityas always used in kartari sense? They are never used in kartari sense. They are used in bhava karmanoh. It is always bhave, which is the kriya itself, or karmani. Okay. Always bhave or karmani. So that is why we have we don't have the kartrupada in prathama. Always, if it is kartari, then the kartrupada would be in prathama. Since it is karmani, the karma pada will be prathama. Asmabhihi pathaha patitavyaha or pataniyaha. Taihi gramaha gantavyaha. Okay. So the karma pada is in prathama. So these are all karmani or bhave pratyayas. Anya prashnaha santi va? Could I ask one thing about, like last week you were talking about nul and then you actually said it was yut? Yes. And that kind of left me a little bit, I don't know, perplexed on it a little bit. And then I was even wondering how yut got that form. That must be replaced by something also. Yeah, you, any pratyaya with you is always replaced by ana. Okay. So vu is always replaced by aka. You've already not out. Exactly. So okay. You. So ana is always liut or liu, and aka is usually nul or such. This one. Right. I knew it was something. I couldn't remember what it was. Thank you. That's it. Now I got it. एकः प्रश्नः देवः is that ekavachanam? Yes, devah dadati. Devah iti ekavachanam. Sorry, I think I didn't get the question. Venkateshwaran Mahoday, kaha prashna? Devah dadati, devasya dadati, devena dadati. That was told in Bahuvachanam. Is it? Oh, sorry, I didn't notice maybe. Devaha is, I mean, the one given here is ekavachanam. So devena dadati, devasya dadati. Yes. There is one more question. What is the name of the pratyaya in pathyam, khadyam, etc.? Okay, I didn't mention because there are actually two pratyayas. One is yat and the other is nyat. Both of them you hear the ya. Say for example, in deya or stheya, it is yat.
but in case of say pathya or karya, it is nyat. Okay, so both of them remain as ya, that is you hear ya at the end. So there is a slight difference in prakriya or how to derive the word depending on what is the difference. Okay, usually for halanta dhatus and for rikaranta dhatus we have nyat. For the ajanta dhatus we have yat. Okay, so yat and nyat are two different pratyayas. So at this stage, I mean, it might be difficult to distinguish. That is why I didn't mention. So they are the yat and nyat pratyayas. Okay. Any other questions? Okay. So atra shashti vibhakti samapta. Shashti vibhakti tu bahu sulabha eva. So it is a kind of miscellaneous. If there is no other vibhakti, you can almost always you can use shashti and get away with it. Okay, so there is something which is frequently used by grammarians to justify all sorts of prayogas. We call it shesha shashti. So the sutra, Paninian sutra itself says shashti sheshe. For the rest you have shashti. So he doesn't define particular cases for shashti. So for everything else you have shashti. Anything else which conveys any kind of relation between two things. So if it is not covered by all other vibhaktis are like exceptions. So if not, you have shashti. So shashti vibhakti is very easy. So in addition, you should remember that kridanta. With kridantas, you have the kartari or karmani shashti. So shashti vibhaktau dvayoho padarthayoho sambandhavachika shashti vibhaktihi iti jnatam. Shashti vibhaktehe rupani api drishtani. Kridantaha namake kechana kridantaha drishtaha. Kridantayoge कर्तरि कर्मणि च षष्ठी विभक्तिः दृष्टा. कृत्य प्रत्यय योगे अनियर् तव्यत् यत् ण्यत् इत्येतेषां योगे षष्ठी अथवा तृतीया इति विभक्तिद्वयं भवति इत्यपि अस्माभिः दृष्टम्. अग्रिमवर्गे सप्तमी विभक्तिम् आरभामहे. रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः. रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं. रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर. गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे. न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो.